पूजा द्रव्या देवानां संप्रोक्षः आत्मानां संप्रोक्षः अपवित्रः पवित्रवान् सर्वावस्थाङ्गतोऽस्मात् यस्मरेत् पुण्डरीकाक्षं स्वाभ्यन्तरसुचिः पुण्डरीकाक्षपुण्डदेवताय नमः प्रार्थना पूर्वनमस्काराञ्जलिश्री ॐ ज्येष्ठराजं ब्रह्मणस्पद आनश्वन्नो विरूपेभ्य वेदं परमं पवित्रं प्रजां गन्धान् द्वारयामि हरिद्रागन्धाय नमः ॐ कपिलाय अतः धूपदीपान्तरेण नैवेद्यानिं संग्रहाणाय स्वाहाय दक्षिणासेतताम्बूलानि समर्पयामि मङ्गलकर्पूरनीराञ्जनदीपानि समर्पयामि मङ्गलं कोसवेन्द्राय महनीयसुरात्मने चक्रवर्ति तनोजयाय दिव्यमङ्गलकर्पूरनीराञ्जनदासप्रीता सुप्रसन्नावरदा भवतु अरुमेदेव सर्वकार्येषु सर्वदा सिद्धिरस्तु गणाधिपतिदेवता सुप्रीता सुप्रसन्ना वरदा भवतु అసలైన తొలి వెలుగు. Follow WhatsApp @తొలి వెలుగు official.